धर्मक्षेत्रे गुरुक्षेत्रे समवेदायुत्सवः मामका पाण्डवश्चैव हिमकौरवः संजय उवाच दुष्वन्तु पाण्डवानीकं यूयं योधनस्तदा आचार्य उपसंगम्य राजा वचनमब्रवीत् पश्येता पाण्डुपुत्रान् आचार्यमहमिच्छनु यूयं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरमहेश्वास धीमार्जुनसमायुधि युधानो व्यातस्य द्रुपदस्य महारथः दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्मान् कर्तुं विशिष्टाय तानि पोदा विचोदमः अयकामसैन्यस्य शरणकामनि इदे भवान् भीष्मस्य कर्णस्य उपशान्तमतिञ्चय अस्माकं कामविकर्णस्य सौमत्तति सदैव च।